धारावाहिकं गीताप्रश्नोत्तरम् अष्टमोऽध्यायः। लेखकः श्रीनारदोपाध्यायः। अर्जुन उवाच भगवन्, एतावत्पर्यन्तं भवता ब्रह्म, अध्यात्मं, कर्म इत्यादिविषये बहुधा कथितम्। तत् ब्रह्म किम् इति ज्ञातुमिच्छामि, कृपया उच्यताम्। श्रीकृष्ण उवाच अस्तु अर्जुन, शृणु। तत् परमम् अक्षरम् अर्थात् निर्गुणं निराकारं परमात्मानं हि त्वं ब्रह्म जानीहि। तदेव सर्वेषां मूलम्, अनादि सीमारहितम् अन्तिमतत्त्वञ्च कथ्यते। अन्यच्च तत् अध्यात्मं किं भगवन्? जीवजगतः यत् अस्तित्वं सत्ता वा तदेव अध्यात्मम् इति नाम्ना विद्धि अर्जुन। तत् कर्म चेत् कीदृशम्? महाप्रलये जीवसमुदायः स्वस्वकर्मभिः सह मयि लीनः भवति। मयि लीनं तं जीवसमुदायं महासर्गादौ कर्मफलभोगार्थं पुनरहं स्वस्मात् प्रकटीकरोमि। अर्थात् शरीरैः सह जीवानां विशेषसम्बन्धकरणं नाम मदीयं त्यागरूपं कर्म कथ्यते। भगवन्, अधिभूतम् इत्युक्ते चेत्? हे अर्जुन, विनश्यत् वस्तुपदार्थादिकं सर्वम् अधिभूतं प्रोक्तम्। अधिदैवं च किं भगवन्? सृष्ट्यादौ इदं प्रथमतया प्रकटितः हिरण्यगर्भः पुरुषः अर्थात् ब्रह्मा हि अधिदैवम् इति नाम्ना ज्ञायते। भगवन्, अधियज्ञः कः? सः क्व तिष्ठति? अधियज्ञः नाम अहमेव अस्मि अर्जुन। एतेषु जीवशरीरेषु अन्तर्यामित्वेन निरन्तरम् अहं स्थितोऽस्मि। कोऽपि अन्तकाले भवन्तं स्मरन् भवन्तं प्राप्नुयात् इति तु समीचीनमेव। परन्तु तत्समये यदि कश्चित् भवन्तं न स्मरेत् तर्हि किं स्यात्? हे पार्थ, यः कोऽपि प्राणी अन्तकाले यादृशं भावं स्मरन् देहं त्यजति, सः अन्तकालिकभावेन भावितः सन् तादृशं भावं हि प्राप्नोति। अर्थात् भावानुसारं शुभाशुभफलं लभते। अन्तकाले भवतः स्मरणं भवेत् इत्यर्थं किं कर्तव्यं मनुष्येण? मया वा? कुन्तीनन्दन, त्वं मयि अर्पितबुद्धिः भव। सर्वेषु कालेषु च मामेव अनुस्मर। पुरतः स्वयम् आपतितं स्वकर्तव्यरूपं युद्धं विना संशयं कुरु। अनेन किं भवेत् प्रभो? एतेन तु त्वन्निश्चयपूर्वकं मामेव प्राप्स्यसि अर्जुन। भगवन्, नियतात्मा मनुष्यः भवतः कीदृशं स्वरूपं विचिन्त्य केन विधिना च भवन्तं प्राप्तुमर्हिष्यति? आम्, सुन्दरः प्रश्नः तव अर्जुन। अहं स्वरूपतः त्रिविधोऽस्मि: सगुणनिराकारकः, निर्गुणनिराकारकः, सगुणसाकारकः चेति। एतेषु मम प्रथमस्य स्वरूपस्य अर्थात् सगुणनिराकारस्य चिन्तनेन मत्प्राप्तिः कथं जायते तच्छृणु। तदेवमस्ति यत् यः मनुष्यः अनन्यचेताः अभ्यासयोगयुक्तः स्यात्, परमं दिव्यपुरुषम् अर्थात् मदीय सगुणनिराकारस्वरूपं चिन्तयन् शरीरं त्यजति, सः मत्स्वरूपम् अधिगच्छति। तत्स्वरूपं कीदृशं भवति भगवन्? तादृशं स्वरूपं तु साक्षात् दिव्यपुरुषस्य भवति। सः पुरुषः सर्वज्ञः, सर्वेषाम् आदिः, सर्वेषां शासकः, सूक्ष्मादपि
सूक्ष्मतरः सर्वेषां धाता भर्ता अचिन्त्यः अज्ञानान्धकाररहितः सूर्यवज्ज्योतिष्मान् च भवति। यः मनुष्यः एतादृशं स्वरूपं सततं चिन्तयति सः भक्तियुक्तजनः अन्तकाले योगबलेन निश्चलमनसा स्वकीयान् प्राणान् भ्रुवोर्मध्ये संस्थाप्य शरीरञ्च त्यक्त्वा तं परमं दिव्यपुरुषं प्राप्नोति। अस्तु भगवन्, निर्गुण निराकारस्य चिन्तनेन च नियतात्मना मनुष्येण त्वं कथं प्राप्स्यसे? पार्थ, ये वेदज्ञातरः मुनयः ते यत् अक्षरं कथयन्ति रागरहिताः यतयः च यत् प्राप्नुवन्ति तत् प्राप्त्यर्थं ब्रह्मचारिभिः यद् ब्रह्मचर्यव्रतम् आचर्यते तत्पदं समासेन कथयामि, शृणु। यः नरः अन्तकाले सर्वाणि इन्द्रियाणि संयम्य मनः हृद्देशे सम्यक् संस्थाप्य प्राणान् मूर्ध्न्याधाय योगधारणाम् आस्थितः च सन् ओम् इति अक्षरब्रह्म उच्चारयन् तथा च मदीयं निर्गुणनिराकारं स्वरूपं चिन्तयन् शरीरं त्यजति सः परमां गतिम् अर्थात् मत्स्वरूपं प्राप्नोति। अस्तु, तज्ज्ञातं मया। पुनश्च भगवन्, भवतः सगुण साकारस्य चिन्तनेन साधकस्य किं स्यात्? हे प्रियार्जुन, यः अनन्यचेताः मद्भक्तः नित्यनिरन्तरं मामेव स्मरति चिन्तयति च सः नित्ययुक्तः योगी मां सुलभतया प्राप्नोति, अर्थात् तस्य कृते अहं सुलभोऽस्मि। भगवत् प्राप्तिद्वारा किं भवेत् भगवन्? ये मद्भक्तजनाः महात्मानः मय्येव परमं प्रेम कृत्वा मां प्राप्नुयुः ते प्रतिक्षणं विनाशशीलमिदं दुःखालयं पुनर्जन्म च न प्राप्नुवन्ति। यदि तादृशानां पुनर्जन्म न भवति तर्हि केषां पुनर्जन्म भवति भगवन्? हे धनञ्जय, आब्रह्मलोकं सर्वे लोकाः पुनरावर्तिनः सन्ति। एतान् लोकान् प्राप्य तेषां पुनरावर्तनं सम्भवति, अर्थात् ते पुनर्जन्म प्राप्नुवन्ति एव। परन्तु हे पार्थ, मां प्राप्य ते पुनः न जायन्ते, अपि तु मत्स्वरूपम् एव प्राप्नुवन्ति। भगवन्, मया स्पष्टं न ज्ञातं यत् ते लोकाः पुनरावर्तिनः इति। तत् कथम्? अर्जुन, ते लोकाः कालावधियुक्ताः सन्ति, अर्थात् नश्वराः सन्ति इति विद्धि। कालावधिः इत्युक्ते किं भगवन्? कालेन सीमिताः एते लोकाः, शृणु। कालतत्त्वस्य ज्ञानिनः जानन्ति यत् ब्रह्मणः एकं दिनं मनुष्यस्य सहस्रयुगसमं भवति। तावान् एव कालावधिः ब्रह्मणः एकः रात्रिसमः भवति। कालद्वयस्य साकल्यात् एतावान् दीर्घकालः ब्रह्मणः एकः अहोरात्रः भवति। ब्रह्मणः दिनारम्भे तस्य सूक्ष्मशरीरात् सर्वे प्राणिनः प्रकटीभवन्ति। पुनश्च ब्रह्मणः रात्र्यारम्भे तस्य सूक्ष्मशरीरे ते सर्वे प्राणिनः विलीयन्ते। प्राणिजगतः अयमेव सृष्टिप्रलयक्रमः स्यात्। एवं किमर्थं वा ते प्राणिनः पुनः पुनः जायन्ते म्रियन्ते च भगवन्? अर्जुन, प्राणिनां समुदायः रागद्वेषयुक्तः स्वभावस्य कारणतः प्रकृतिवशः भवति। अतः ब्रह्मणि जागरिते अर्थात् दिनारम्भे ते तस्मात् उत्पद्यन्ते। ब्रह्मणि सुप्ते सति अर्थात् रात्र्यारम्भे च ते तस्मिन् विलीयन्ते। भगवन्, ब्रह्मणोऽपि अर्थात् अव्यक्तात् अपि अन्यः कश्चन श्रेष्ठः अस्ति किम्, यश्च न कदापि विनश्यति?
शोभना जिज्ञासा तव अर्जुन। ब्रह्मणोऽपि श्रेष्ठः अस्ति एकः, सनातनः निरन्तरं विद्यमानः भावरूपः अव्यक्तः, यश्च परमात्मा इति नाम्ना ज्ञायते। यः सर्वेषु प्राणिषु विनश्यत्सु अपि न नश्यति, स एव अव्यक्तः अक्षरः परमगतिः इति विविधैः नामभिः आख्यायते। यं प्राप्य जीवाः पुनः दुःखमये संसारेऽस्मिन् न आवर्तन्ते, तदेव मदीयं परमं धाम, अर्थात् मत्स्वरूपं वर्तते। अर्जुन, परमसाधकः मनुष्यः पुनर्जन्म अप्राप्य भवतः परमं धाम अथवा भवत्स्वरूपं प्राप्नुयात् इति तत् कथं भगवन्? हे परन्तप अर्जुन, यस्य अन्तर्गतानि इमानि सर्वाणि भूतानि विराजन्ते, येन च सम्पूर्णः संसारः व्याप्तोऽस्ति, सः परमपुरुषः परमात्मा केवलम् अनन्यभक्त्या हि प्राप्तुं शक्यते। संसारेण सह येषां सम्बन्धः न स्यात् तेषां किं भवति भगवन्? हे पार्थ, संसारात् सम्बन्धरहिताः प्राणिनः येन मार्गेण गताः ते पुनः संसारे न आयान्ति, परन्तु संसारेण सह सम्बन्धयुक्ताः प्राणिनः येन मार्गेण गताः ते पुनः संसारं प्रत्यागच्छन्ति। एतादृशौ द्वौ मार्गौ स्तः अर्जुन। कौ तौ मार्गौ भगवन्? आम्, कथयिष्यामि। सावधानपूर्वकं शृणु पार्थ। सूर्यप्रकाशपूर्णे दिवाकाले शुक्लपक्षे सूर्यस्य उत्तरायणकाले ये मृताः ते अनेन शुक्लमार्गेण शरीरं त्यक्त्वा गताः ब्रह्मविदः जनाः ब्रह्म प्राप्नुवन्ति। ते पुनः संसारे नायान्ति, परन्तु धूमकाले रात्रौ कृष्णपक्षे सूर्यस्य दक्षिणायनकाले शरीरं परित्यज्य अनेन कृष्णमार्गेण गताः सकामयुक्ताः मनुष्याः स्वर्गादीनां लोकानां सुखभोगादिकं भुक्त्वा पुनः अस्मिन् मर्त्यलोके समागच्छन्ति। भगवन्, एतौ द्वौ मार्गौ कदारभ्य प्रवर्तमानौ स्तः? एतौ द्वौ मार्गौ तु अनादि स्तः अर्जुन। एकेन ब्रह्मलोकः प्राप्यते, अपरेण च स्वर्गसुखं भुक्त्वा पुनः संसारः प्रत्यागम्यते। यदि पुनरागमनं न इष्यते तर्हि किं कर्तव्यं भगवन्? हे भारत, अनयोः द्वयोः मार्गयोः अन्तिमपरिणामं सम्यक् विज्ञाय कश्चनापि योगी न मुह्यति। तस्मात् त्वमपि सर्वेषु कालेषु योगयुक्तः भव, अर्थात् संसारात् सर्वथा निर्लिप्तः निर्विकारः च भव। अर्जुन, योगिना भूयते चेत् अत्र कः लाभः भगवन्? पार्थ, वेदेषु यज्ञेषु तपस्सु दानेषु च यानि पुण्यफलानि कथितानि सन्ति, तानि सर्वाणि अतिक्रम्य मनुष्यः स्वकीयम् आदिस्रोतस्वरूपं परमात्मानम् अधिगच्छति इति श्रीमद्भगवद्गीता मूलग्रन्थम् आधारीकृत्य सज्जीकृते अस्मिन् गीताप्रश्नोत्तरे अक्षरब्रह्मयोगनामकः 8मोऽध्यायः सम्पूर्णः। श्रीकृष्णार्पणमस्तु।